अथ श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे षट्त्रिंशः सर्गः। भूय एव महातेजा हनुमान् मारुतात्मजः अब्रवीत् प्रसृतं वाक्यं सीताप्रत्ययकारणात्। वानरोऽहं महाभागे दूतो रामस्य धीमतः। रामनामाङ्कितं चेदं पश्य देव्यङ्गुलीयकम्। प्रत्ययार्थं तवानीतं तेन दत्तं महात्मना। समास्वसि हि भद्रन्ते क्षीणदुःखफलाह्यसि। गृहीत्वा प्रेक्षमाणा सा भर्तुर्करविभूषणम्। भर्तारमिव सम्प्राप्ता जानकी मुदिताभवत्। चारु तद्वदनं तस्यास्ताम्रशुक्लायते क्षणम्। अशोभत विशालाक्षा राहुमुक्त इवोढुराट्। ततः सा ह्रीमती बाला भर्तृसन्देशहर्षिता। परितुष्टा प्रियं कृत्वा प्रशंस महाकपिम्। विक्रान्तस्त्वं समर्थस्त्वं प्राज्ञस्त्वं वानरोत्तम। येनेदं राक्षसपदं त्वयैकेन प्रदर्शितम्। शतयोजनविस्तीर्णः सागरो मकरालयः। विक्रमश्लाघनीयेन क्रमता गोष्पदीकृतः। न हि त्वां प्राकृतं मन्ये वानरं वानरर्षभा। यस्य ते नास्ति सन्त्रासा रावणन्नापि सम्भ्रमः। अर्हसे च कपिश्रेष्ठा मया समभिभाषितुम्। यज्ञसि प्रहिषेतस्तेन रामेण विदितात्मना। प्रेषयिष्यति दुर्धर्षा रामो न ह्यपरीक्षितम्। पराक्रममविज्ञाय मत्सकाशं विशेषतः। दिष्ट्या च कुशली रामो धर्मात्मा सत्यसङ्गरः। लक्ष्मणश्च महातेजा सुमित्रानन्दवर्धनः। कुशली यदि काकुत्स्थः सागरमेखलाम्। महीं दहति कोपेन युगान्ताग्निरिवोत्थितः। अथवा शक्तिमन्तौ तौ सुराणामपि निग्रहे। ममैव तु न दुःखानाम् अस्ति मन्ये विपर्ययः। कच्चिन्न व्यतितो रामः कच्चिन्न परितप्यते। उत्तराणि च कार्याणि कुरुते पुरुषोत्तमः। कच्चिन्न दीनः सम्भ्राता कार्येषु च न मुह्याति। कच्चित् पुरुषकार्याणि कुरुते नृपते सुतः। द्विविधं त्रिविधोपायम् उपयामपि सेवते। विजिगीषुः कच्चित् मित्रेषु च परन्तपः। कच्चिन्मित्राणि लभते अमित्रैश्चाप्यभिगम्यते। कच्चित् कल्याणमित्रश्च मित्रैश्चापि पुरस्कृतः। कच्चिदाशास्ति देवानां प्रसादं पार्थिवात्मजः। कच्चित् पुरुषकारं च दैवं च प्रतिपद्यते। कच्चिन्न विगत स्नेह प्रसादान्मयि राघवः। कच्चिन्मां व्यसनादास्मान् मोक्षयिष्यति वानर। सुखानामुचितो नित्यम् असुखानामसूचितः। दुःखमुत्तरमासाद्य कच्चिद्रामो न सीदति। कौसल्यायास्तथा कच्चित् सुमित्रायास्तथैव च। अविघ्नं श्रूयते कच्चित्
कुशलं भरतस्य च। मन्निमित्तेन मनार्हा कच्चिच्छोकेन राघवः कच्चिन्नान्यमनारामः कच्चिन्मां तारयिष्यति कच्चिदौक्षीहीणीं भीमां भरतो भ्रातृवत्सलः ध्वजिनीं मन्त्रिभिर्गुप्तां प्रेषयिष्यति मत्कृतेः वानराधिपतिः श्रीमान् सुग्रीवः कच्चिदेष्यति मत्कृते हरिभिर्वीरैर्वृदोदन्तनकायुधैः कच्चिच्च लक्ष्मणः शूरः सुमित्रानन्दवर्धनः अस्त्रविच्चरजालेन राक्षसान् विदमिष्यति रौद्रेण कच्चिदस्त्रेण ज्वलता निहतं रणे द्रक्ष्यामल्पेन कालेन रावणं ससुहृज्जनम् कच्चिन्न तद्धेमसमानवर्णं तस्याननं पद्मसमानगन्धी मया विना शुष्यति शोकधीनं जलक्षये पद्ममिवातपेन धर्मापदेशात्यजतश्च राज्यं मां चाप्यरण्यं नयतः पदातिं नासीद्यथा यस्य न भीर्न शोकः कच्चिच्च धैर्यं हृदये करोति न चास्य माता न पिता च नान्या स्नेहदिशिष्टोऽस्ति मया समो वा तावत्त्वहं दूतजीजीविषेयं यावत् प्रवृत्तिं शृणयां प्रियस्य इतीव देवि वचनं महार्तं तं वानरेन्द्रं मधुरार्थमुक्त्वा श्रोतुं पुनस्तस्य वचोभिरामं रामार्थयुक्तं विरराम राम सीताया वचनं श्रुत्वा मारुतिर्भीमविक्रमः शिरस्यञ्जलिमादाय वाक्यमुत्तरमब्रवीत् नत्वामि हस्तां जानिते रामः कमललोचने तेन त्वां नानयित्यासु सचीमिव पुरन्दरः श्रुत्वैव तु वचो मह्यं क्षिप्रमेष्यति राघवः चमुं प्रकर्षन् महतिं हर्यवृक्षगणसङ्कुलां विष्टम्बयित्वा बाणौघो रक्षोभ्यं वरुणालयं करिष्यति पुरीं लङ्कां काकुत्स्थः शान्तराक्षसां तत्र यद्यन्तरा मृत्युर्यदि देवः सहासुराः स्थास्यन्ति पतिरामस्य सतनापि वदिष्यति तवादर्शनजेनार्ये शोकेन स परिप्लुतः न शर्म लभते रामः सिंहार्दित इव द्वीपः मलयेन च विन्ध्येन मेरुणा मन्दरेण च दुर्ध्वरेण च तै देवी शपे मूलफलेन च यदा सुनयनं वल्गुबिम्बोष्टं चारुकुण्डलं मुखं द्रक्ष्यसि रामस्य पूर्णचन्द्रमिवोदितं क्षिप्रं द्रक्ष्यसि वैदेही रामं प्रस्रवणे गिरौ शतक्रतुमिवासीनं नाकपुष्पस्य मूर्धनि न मांसं राघवो भुङ्क्ते न चापि मधुसेवते वन्यं सुविहितं नित्यं भक्तमिस्नाति पञ्चमं नैव दंसान्न मशकान्न कीटान्न सरीसृपान् राघवोपनयेद्गात्रा त्वद्गतेनान्तरात्मना नित्यं जानपरो रामो नित्यं शोकपरायणः नान्यच्चिन्तयते किञ्चित् स तु कामवशं गतः अनिद्रः सततं रामः सुप्तोऽपि च नरोत्तमः सीतेति मधुरां वाणीं व्याहरन् प्रतिबुध्यते दुष्टा फलं वा पुष्पं वा यद्वान्यत्
सुमनोहरं बहुसोहा प्रियेत्येवं स्वसं स्वामिभिभाष्यते स देवि नित्यं परितप्यमानस्त्वमेव सीतेत्यभिभाषमाणः दृढव्रतो राजसुतो महात्मा तवैव लाभाय कृतप्रयत्नः सा रामसङ्कीर्तनभीतशोका रामस्य शोकेन समानशोका शरन्मुखे साम्बुदशेषचन्द्रा निषेव वैदेहसुता बभूव इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे षट्त्रिंशः सर्गः। हत श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे सप्तत्रिंशः सर्गः। सीता तद्वचनं श्रुत्वा पूर्णचन्द्रनिभानना हनुमन्तमुवाचेदं धर्मार्थसहितं वचः अमृतं विषसंसृष्टं त्वया वानरभाषितं यच्च नान्यमनारामो यच्च शोकपरायणः ऐश्वर्ये वा सुविस्तीर्णे व्यसने वा सुधारुणे रज्ज्वेव पुरुषं बद्ध्वा कृतान्तः परिकर्षति विदुर्नूनमसंहार्याः प्राणिनां प्लवगोत्तमा सौमित्रं मां च रामं च व्यसनैः पश्य मोहितान् शोकास्यास्य कदापारं राघवोऽधिगमष्यति प्लवमानः परिश्रान्ता हतस्नौ सागरे यथा राक्षसानां वधं कृत्वा सूदयित्वा च रावणं लङ्कामुन्मीलितां कृत्वा कदा द्रक्ष्यति मां पतिः स वाच्यः सन्त्वरस्वेति यावदेव न पूर्यते अयं संवत्सरः कालास्तावद्धि मम जीवितं वर्तते दशमो मासौ द्वौ तु शेषौ प्लवङ्गम रावणेन नृशंसेन समयो यः कृतो मम विभीषणेन च भ्रात्रा मम निर्यातनं प्रति अनुनीत प्रयत्नेन न च तत्कुरुते मतिम् मम प्रतिप्रधानं हि रावणस्य न रोचते रावणं मार्गते संख्ये मृत्युः कालवशं गतं ज्येष्ठा कन्या नला नाम विभीषणसुता कपे तया ममेदमाख्यातं मात्रा प्रहितया स्वयं अविन्ध्यो नाम मेधावी विद्वान् राक्षसपुङ्गवः द्युतिमान् शीलवान् वृद्धो रावणस्य सुसम्मतः रामक्षयमनुप्राप्तं रक्षसां प्रत्यचोदयत् न च तस्य स दुष्टात्मा शृणोति वचनं हितम् असंशयं हरिश्रेष्ठा क्षिप्रं मां प्राप्स्यते पतिः अंतरात्मा हि मे शुद्धस्तस्मिन् च बहवो गुणाः उत्साहः परुषं सत्वं आनृशंस्यं कृतज्ञता विक्रमच्च प्रभावच्च सन्ति वानरराघवे चतुर्दशसहस्राणि राक्षसानां जगानयः जनस्थाने विना भ्रात्रा शत्रुः कस्तस्य नो द्विजेत् न स शक्युस्तुलयुतं व्यसनैः पुरुषर्षवः अहं तस्य प्रभावाज्ञा शक्रस्येव पुलोमजा शरजालांशुमान् शूरः कपे रामादिवाकरः शत्रुरक्षोमयं तोयम् उपशोषं नयिष्यति इति सञ्चल्पमानां तां रामार्थे शोककर्षितां
अश्रुसम्पूर्णनयनाम् उवाच वचनं कपिः कृत्वैव तु वचे मह्यं क्षिप्रमेष्यति राघवः चमूं प्रकर्षन् महतीं हार्यवृक्षगणसङ्कुलाम् अथवा मोचयिष्यामि त्वामैद्वैत्ववरानने अस्मादुःखादुपारोह मम पृष्ठमनिन्दिते त्वां तु पृष्ठगतां कृत्वा सन्तरिष्यामि सागरम् शक्तिरस्ति हि मे वूढुं लङ्कामपि स रावणाम् अहं प्रस्रवणस्ताय राघवायाध्यमैथिली प्रापयिष्यामि सक्राय हव्यं हुतमिवानलः द्रक्षस्यद्यैव वैदेही राघवं सह लक्ष्मणं व्यवसाय समायुक्तं विष्णुं दैत्यवधे यथा तद्दर्शनकृतोत्साहम् आश्रमस्थं महाबलं पुरन्दरमिवासीनं नाकराजस्य मूर्धनि पृष्ठमारोहामि देवी मा वीक्षांक्षस्व शोभने योगमन्विच्य रामेण शशाङ्केनेव रोहिणी कदयन्तीव चन्द्रेण सूर्येण च महार्चिषा मत्पृष्ठमधिरुह्या त्वं ताराकाशे महार्णवौ न हि मे सम्प्रयातस्य त्वामितो नयते गणे अनुगन्तुं गतिं शक्ताः सर्वे लङ्कानिवासिनः यथैवाहमिहा प्राप्तस्तथैवाहमसंशयः यस्यामि पश्य वैदेही त्वामुद्यम्य विहायसं मैथिली तु हरिश्रेष्ठात् श्रुत्वा वचनमद्भुतं हर्षविस्मत सर्वाङ्गी हनुमन्तमधाब्रिवत् हनुमान् दूरमध्वानं कथं मा वीडुमिच्छसि तदेव खलु ते मन्ये कपित्वं हरियूथपः कथं वाल्पशरीरस्त्वं मामितो नेतुमिच्छसि सकाशं मानवेन्द्रस्य भर्तुर्मे प्लवगर्षवा सीताय वचनं श्रुत्वा हनुमान् मारुतात्मजः चिन्तयामास लक्ष्मीवान् नवं परिभवं कृतं न मे जानाति सत्वं वा प्रभावां वासिते क्षणा तस्मत् पश्यतु वैदेही यद्रूपं मम कामतः इति संचिन्त्य हनुमान् तदा प्लवगसत्तमः दर्शयामास वैदेह्या स्वरूपमरिमर्दनः स तस्मात् पादपाद्धीमान् आप्लुत्य प्लवगर्षभः ततो वद्धितुमारेभे सीता प्रत्ययकारणात् मेरुमन्दरशङ्काशार् भवौ दीप्तानलप्रभः अग्रतो व्यवतस्ते च सीताया वानरोत्तमः हरिपर्वतशङ्कासास्ताम्रवक्त्रो महाबलः वज्रदंष्ट्रनको भीमर्वैदेहीमिदमब्रवीत् सपर्वतवनोद्देशां साट्टप्राकारतोरणाम् लङ्कामिमां सनाथां वा नयितुं शक्तिरस्ति मे तदवस्थाप्यतां बुद्धिरलं देवि विकाङ्क्षया विशोकं कुरु वैदेही राघवं सह लक्ष्मणं तं दृष्ट्वा भीमसङ्कासं उवाच जनकात्मजा पद्मपत्रविशालाक्षी मारुतस्यौरसंसुतं तव सत्त्वं बलं चैव विजानामि महाकपे वायोरिव गतिं चापि तेजाच्चाग्नेर्विभाद्भुतम्
प्राकृतोऽन्यकदं चेमां भूमिमागन्तुमर्हति उदधेरप्रयेयस्या पारं वानरपुङ्गवा जानामि गमने शक्तिं नयने चापि ते मम अवश्यं सम्प्रदार्यासु कार्यसिद्धिर्महात्मनः अयुक्तं तु कपि श्रेष्ठा मम गन्तुं त्वया नघा वायुवेगसवेगस्य वेगो मां मोहयेत्तव अहमाकाशमापन्ना न ह्युपर्युपरि सागरं प्रपतेयं हि ते पृष्ठाद् भयाद्वेगेन गच्छतः पतिता सागरे चाहं तिमिनक्रजुषाकुले भवेयामासु विवासा यादसामान्नुमुत्तमं न च सख्ये त्वया सार्धं गन्तुं शत्रुविनाशन कलत्रवति सन्देहस्त्वय्यपि स्यादसंशयः ह्रियमाणान् तु मां दृष्ट्वा राक्षसा भीमविक्रमाः अनुगच्छेचुयारादिष्टा रावणेन दुरात्मना तैस्त्वं परिवृतश्चूरैर्शूलमुद्गरपाणिभिः भवेस्त्वं संशयं प्राप्तुर्मया वीरकळत्रवान् सायुधा बहवो व्योम्नि रक्षसास्त्रं निरायुधः कथं शक्ष्यति संयातुं मां चैव परिरक्षितुं युद्धमानस्य रक्षोभिस्तव तैर्क्रूरकर्मभिः प्रपतेयं हि ते पृष्ठाद् भयात्ता कपि सत्तमा अध रक्षांसि भीमानि महान्ति बलवन्ति च कथञ्चित् सम्पारये त्वां जयेयुः कपि सत्तमा अथवा युध्यमानस्य पतेयं विमुखस्य ते पतितां च गृहीत्वा मां नयेयुः पापराक्षसाः मां वा हरेयुस्वतस्तां विषयेयुरधापि वा अव्यवस्थौ हि दृश्यते युद्धे जयपराजयौ अहं वापि विपद्येयं रक्षोभिरवितर्जिता त्वत्प्रयत्नो हरिश्रेष्ठा भवेन्निष्फल एव तु कामं त्वमसि पर्याप्तः निहन्तुं सर्वरक्षसां राघवस्य यशो हीयेत् त्वया सस्तैस्तु राक्षसैः अथवादाय रक्षांसि न्यसेयः संहृते हि मां यत्र तेनाभिजानीयः हरयो नापि राघवौ आरम्भस्तु मदर्थोऽयं ततस्तव निरर्धकः त्वया हि सह रामस्य महानागमने गुणः मयि जीवितमायत्तं राघवस्य महात्मनः भ्रातॄणां च महाबाहो तव राजकुलस्य च तौ निरासौ मदर्थं तु शोकसन्तापकर्षितौ सह सर्वर्क्ष हरिभिश्चक्षतः प्राणसङ्ग्रहं भर्तृभक्तिं पुरस्कृत्य रामधन्यस्य वानरा न स्पृशामि शरीरं तु पुंसो वानरपुङ्गवा यदहं गात्र संस्पर्शं रावणस्य बलाद्गता अनीशा किं करिष्यामि विनाथा विवसासति यदि रामो दशग्रीवम् इह हत्वा सबान्धवं मामितो गृह्या गच्छेत तत्तस्य सदृशं भवेत् श्रुत्वा हि दृष्टा च मया पराक्रमा महात्मनस्तस्य रणावमर्दिनः न देव गन्धर्वभुजङ्गराक्षसा भवन्ति रामेण समाहि संयुगे समीक्ष्य तं संयति चित्रकार्मुकं
महाबलं वासवतुल्यविक्रमं सलक्ष्मणं कोविषहेतराघवं हुतासनं दीप्तमिवानिलिरेत्रितं सलक्ष्मणं राघवमाजिमर्दनं दिशागजं मत्तमिव व्यवस्थितं सहेतको वानरमुख्यसंयुगे युगान्तसूर्यप्रतिमं शरार्चिषं समे हरिश्रेष्ठ सलक्ष्मणं पतिं सयूथपं क्षिप्रमिहोपपादाय चिराय रामं प्रति शोककर्षितां कुरुष्व मां वानरमुख्यहर्षिताम् इत्यार्षे श्रीमद् रामायणे आदिकाव्ये सुन्दरकाण्डे 37 सर्गः।